ज्वाला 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 जाल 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 अब्धि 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 मुद्रं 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 क्षितिवलयम् क्षितिवलयं क्षितिवलयम् इव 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 आबिभ्रति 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 नेमिचक्रम् नेमिचक्रं नेमिचक्रं नागेन्द्रस्य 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 इव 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 नाभेः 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 फणपरिषत् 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 इव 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 प्रौढ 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 रत्नप्रकाश रत्नप्रकाशा रत्नप्रकाशा दत्तां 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 वह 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 दिव्यहेतेः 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 मतिं मतिं मतिम् अरविततिः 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 ख्यात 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 साहस्रसङ्ख्या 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 सङ्ख्यावत् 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 सङ्घ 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 चित्त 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 श्रवण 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 हरगुण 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 स्यन्ति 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 सन्दर्भ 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 गर्भां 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 ज्वालाजालाब्धि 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 मुद्रं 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 क्षितिवलयमिव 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 आबिभ्रति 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 नेमिचक्रम् नेमिचक्रं नेमिचक्रं नागेन्द्रस्येव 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 नाभेः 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 फणपरिषदिव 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 प्रौढरत्नप्रकाश प्रौढरत्नप्रकाशा प्रौढरत्नप्रकाशा दत्तां वो दिव्यहेतेः दत्तां वो दिव्यहेतेः दत्तां वो दिव्यहेतेः मतिमरविततिः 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 ख्यात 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 साहस्रसङ्ख्या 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 सङ्ख्यावत्सङ्घचित्त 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 श्रवण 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 हरगुणस्यन्ति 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 सन्दर्भगर्भां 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 ज्वालाज्वालाब्धिमुद्रं क्षितिवलयमिवाबिभ्रति नेमिचक्रम् ज्वालाजालाब्धिमुद्रं क्षितिवलयमिवा बिभ्रति नेमिचक्रं ज्वालाजालाब्धिमुद्रं क्षितिवलयमिवा बिभ्रति नेमिचक्रम्
नागेन्द्रस्येव नाभेः फणपरिषदिव प्रौढरत्नप्रकाश नागेन्द्रस्येव नाभेः फणपरिषदिवा प्रौढरत्नप्रकाशा नागेन्द्रस्येव नाभेः फणपरिषदिवा प्रौढरत्नप्रकाशा दत्तां वो दिव्यहेतेः मतिमरविततिः ख्यातसाहस्रसङ्ख्या दत्तां वो दिव्यहेतेः मतिमरविततिः ख्यातसाहस्रसङ्ख्या दत्तां वो दिव्यहेतेः मतिमरविततिः ख्यातसाहस्रसङ्ख्या सङ्ख्यावत्सङ्घचित्त श्रवणहरगुणस्यन्ति सन्दर्भगर्भाम् सङ्ख्यावत्सङ्घचित्त श्रवणहरगुणस्यन्ति सन्दर्भगर्भाम् सङ्ख्यावत्सङ्घचित्त श्रवणहरगुणस्यन्ति सन्दर्भगर्भाम् ज्वालाजालाब्धिमुद्रं क्षितिवलयमिवा बिभ्रती नेमिचक्रम् नागेन्द्रस्येव नाभेः फणपरिषदिवः प्रौढरत्नप्रकाशा दत्तां वो दिव्यहेतेः मतिमरविततिः ख्यातसाहस्रसङ्ख्या सङ्ख्यावत्सङ्घचित्त श्रवणहरगुणस्यन्ति सन्दर्भगर्भाम्